न केवलम उत्तराखंड प्रदेशे, ये क्या हो गया, न केवलम उत्तराखंड प्रदेशे अपितु संपूर्णे विश्वे यत्र यत्र भारतीयाः निवसन्ति, यत्र यत्र भारतीया संस्कृतिः तत्र प्रसृता वर्तते, यत्र यत्र भारतीयां संस्कृतिं जीवन्ति जनाः, तत्र तत्र सर्वत्र सप्ताहे अस्मिन् संस्कृत सप्ताहत्वेन तत्र आयोजनं क्रियते। अस्मिन्नेव क्रमे अद्य अन्तिमे दिवसे संपूर्णे भारते नहीं अपितु संपूर्णे विश्वे विश्वस्य नैके देशाः सन्ति यत्र संस्कृत भाषायाः व्यवहार भाषां कर्तुं प्रचाराय प्रसाराय संलग्ना वर्तते। संस्कृत भारती माध्यमेन आयोजिते अस्मिन् संस्कृत भारती उत्तरांचल माध्यमेन आयोजिते अस्मिन् युव संस्कृत कवि सम्मेलने भवतां सर्वेषां भवतीनांच अयम् अरविन्दः सादरं हार्दं च स्वागतं व्याहरति प्रणमति। मान्याः, अयम् अवसरः अस्माकं संस्कृतज्ञानां, संस्कृतानुरागिणां, संस्कृतसेवकानां वर्तते। एतेषां सर्वेषामपि मुख्यं दायित्वं भवति यत् संस्कृतं तावत् तद्दिनं प्राप्स्यति यदा सर्वेषामपि भारतीयानां, न केवलं भारतीयानां अपितु अन्ये ये भारतीयाः सन्ति विश्वस्य विभिन्नेषु देशेषु, तेषां सर्वेषामपि मुखे संस्कृतं भवेत् इति कामनया एव एतादृशानि सम्मेलनानि आयोजनानि च भवन्ति इत्यालक्ष्यैव वयम् अत्र समुपस्थिताः। ये अत्र समुपस्थिताः सन्ति, पुनरेकवारं यावत् अस्माकं अस्य सम्मेलनस्य अध्यक्षाः नहीं आगमिष्यन्ति, अस्माकं संरक्षकाः प्रोफेसर प्रेमचंद्र शास्त्री वर्याः, अस्माकं मार्गदर्शकाः ये प्रांत संगठन मंत्रिणः सन्ति, श्रीमन्तः योगेश विद्यार्थी वर्याः नहीं आगच्छन्ति, तेषां योजनं नहीं भवति। तदानीं यावत् वयं तत्र विषयस्मिन् चर्चां कुर्मः यदा अस्य कार्यक्रमस्य सञ्चालकः श्रीमान् संचालनाय सम्यक् संचालनाय सूत्राधारत्वेन अत्र समुपस्थितः नहीं भवति, तावत् वयं तत्र विषयस्मिन् चर्चां कुर्मः। मान्याः, वयं भारतीयाः, संस्कृतम् अस्माकं माता। अस्माकं भारतीयानां कृते संस्कृतस्य किं महत्त्वं वर्तते, संस्कृतस्य महत्त्वम् आलक्ष्य अस्माकं गुरुवर्याः प्रोफेसर अभिराज राजेंद्र मिश्र वर्याः कथयन्ति, मातुः स्तन्यं विना यथा बालो न पुष्टिमर्हति, समाजो भारतीयोऽयं तथैव संस्कृतं विना। अयम् अस्माकं भारतीय समाजः तथैव वर्तते संस्कृतं विना, यथा मातुः स्तन्यं विना कश्चित् बालः भवति। इदमेव संस्कृतस्य महत्त्वं, मूर्ध्नि स्थितं वर्तते संस्कृतस्य महत्त्वं। बन्धो मित्राणि, अस्माकं ये ज्येष्ठाः विद्वांसाः समुपस्थिताः सन्ति, संस्कृतस्य महत्त्वम् आलक्ष्य एव वयम् अत्र समुपस्थिताः। अस्माकं देशस्य मान्यमान्याः प्रधानमन्त्रिणः संस्कृत सप्ताहस्य आयोजनाय संकेतितः आसीत्। पत्राचार माध्यमेन ते वयं सूचिताः तैः। अतः एतत् पुनीतं कर्तव्यम् आदाय वयम् अत्र कवि सम्मेलने, यूनां कृते आयोजिते कवि सम्मेलने, यूनां कृते यूनां पक्षतश्च आयोजिते अस्मिन् संस्कृत कवि सम्मेलने भवतां सार्धं भवतां सर्वेषां हार्दं स्वागतम् अभिनन्दनं च वन्दनम्। अत्र हरिद्वारतः उत्तरांचल संस्कृत अकादमी पक्षतः
कार्यक्रमे अस्मिन् देशस्य विभिन्नेषु प्रान्तेषु संस्कृत कवयः संलग्नाः सन्ति, योजिताः सन्ति, विभिन्नात् प्रान्तात् संयुक्ताः सन्ति। तेषां सर्वेषामपि यूनां कवीनां हार्दं स्वागतं व्याहरत् अयम् अरविन्दः। विशाल जी, औपचारिकं स्वागतं मया वचोभिः कृतम्। अग्रे कार्यक्रमं नेतुं अग्रे सारयितुं भवान् आहूतः मया इदानीं विशाल भट्टः। जी धन्यवादाः गुरुभ्यो सर्वेभ्यो सादरं नमस्काराः। भवतां सर्वेषामपि संस्कृतानुरागिणां संस्कृत युव कवीनाम् अस्मिन् युव संस्कृत कवि समवाये संस्कृत भारती उत्तरांचलं पक्षतः हार्दिकं स्वागतम् अभिनन्दनं च। मान्याः, यथा भवद्भिः ज्ञायते एव संस्कृत भारत्याः कार्यविषये संस्कृत भारती न केवलं भारते अपितु समग्रेपि विश्वे संस्कृत भाषायाः प्रचाराय प्रसाराय संरक्षणाय संवर्धनाय च 24 वर्षेभ्यः अहर्निशं प्रयतमाना वर्तते, येन साम्प्रतं निखिलेपि विश्वे संस्कृतमयं वातावरणं दृश्यमानं वर्तते। एतत् सर्वं संस्कृत भारत्याः तपोनिष्ठानां संस्कृताय समर्पित जीवनानां प्रचारकाणां संस्कृत बान्धवानां संगठन कार्ये समर्पितानां कार्यकर्तॄणां महता प्रयासेन परिश्रमेण जातम् अस्ति। अतः साम्प्रतं समग्रेपि विश्वे संस्कृत सप्ताहस्य आयोजनं क्रियमाणम् अस्ति। अद्य नैकेषु विश्वविद्यालयेषु नैकासु संस्थासु संस्कृत सप्ताहस्य समारोपक कार्यक्रमः प्रवर्तमानः वर्तते। अस्यामेव श्रृंखलायाम् उत्तराखंड संस्कृत भारत्याः अपि इदं यूनां कवीनां कृते युवा कवि सम्मेलनम् इदम् आयोजितं वर्तते। अत्र भवतां पुनः पुण्येन स्वागतं करोमि। अस्माकं कार्यक्रमस्य ये संरक्षकाः सन्ति प्रोफेसर प्रेमचंद्र शास्त्री महोदयाः, ते उत्तराखंड आयुर्वेद विश्वविद्यालयस्य गुरुकुल परिसरे संहिता संस्कृत सिद्धांत विभागे विभागाध्यक्षाः सन्ति। तेषां संरक्षणे अयं कार्यक्रमः प्रवर्तमानः वर्तते। तथैव येषां मार्गदर्शनेन वयम् इदं कार्यक्रमम् आयोजितवन्तः ते सन्ति संस्कृत भारत्यै समर्पित जीवनाः। संस्कृत भारत्याः उत्तरांचल प्रान्तस्य प्रान्त संगठन मंत्रिणः श्रीमन्तः योगेश विद्यार्थी महोदयाः। कार्यक्रमस्य ये आयोजकाः संयोजकाः सन्ति ते सन्ति अस्मत् गुरवः डॉक्टर अरविंद नारायण मिश्र महोदयाः। भवन्तः उत्तराखंड संस्कृत विश्वविद्यालये हरिद्वारे शिक्षा शास्त्र विभागे सहाचार्याः सन्ति। तथा च संस्कृत भारत्याः अपि भवतां पार्श्वे हरिद्वार जनपदस्य जनपद संयोजकम् इति दायित्वम् अस्ति। भवतां प्रेरणया एव अस्माभिः अयं कार्यक्रमः आयोज्यते। तथैव ये अस्मत् कार्यक्रमस्य अध्यक्षाः सन्ति ते सन्ति पूज्याः गुरवः डॉक्टर प्रकाश चंद्र पंत महाभागाः। भवन्तः उत्तराखंड संस्कृत विश्वविद्यालये शिक्षा शास्त्र विभागे सहाचार्याः सन्ति। भवतामपि स्वागतम् अभिनन्दनम्। अन्येभ्यः विविधेभ्यः प्रदेशेभ्यः विविधेभ्यः विश्वविद्यालयेभ्यः
युवानः कवयः संस्कृत समाराधकाः संस्कृत काव्य रचनायां ये अहर्निशं प्रयतमानाः सन्ति तादृशाः मम बान्धवाः भगिन्यश्च भवतां सर्वेषामपि हार्दिकं स्वागतं कुर्वन् साक्षात् अहं काव्यपाठाय सर्वादौ तत्र केन्द्रीय संस्कृत विश्वविद्यालयस्य देहली परिसरात् डॉक्टर मनीष जुगरान महोदयम् आकारयामि। भवन्तः काव्यपाठं श्रावयित्वा अस्मान् सर्वान् अपि आप्लावयन्तु। भवन्तः शिक्षाशास्त्र विभागे सहायकाचार्याः वर्तन्ते, कवयः सन्ति, संस्कृताय समर्पित जीवनाः सन्ति, संस्कृत प्रचाराय सर्वदा कटिबद्धाः भवन्ति। अस्माकं सर्वेषामपि प्रेरकाः साम्प्रतं भवन्तः सादरं विनिवेद्यन्ते। काव्यपाठाय डॉक्टर मनीष जुगरान महोदय। स्वागतं स्वागतं। नमस्कारः। वागर्थाविव संपृक्तो वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। संस्कृत भारती उत्तरांचल प्रांत द्वारा आयोज्यमानेऽस्मिन् कवि समवाये विद्वांसः कवयः तत्र विशिष्य समुपस्थिताः अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य रघुनाथ कीर्ति परिसरस्य निदेशकाः गुरुतुल्याः आचार्याः वनमाली विश्वाल महोदयाः अस्य कवि समवायस्य संरक्षकाः अस्माकं पूज्याः आचार्याः अस्य संयोजकाः आचार्याः अरविंद नारायण मिश्र महोदयाः डॉक्टर प्रकाश पंत महोदयाः उपस्थिताः अन्येपि सर्वेपि युवा मित्राणि च भवतां पुरस्ताद् अस्मिन् कवि समवाये काञ्चित् श्रीगुणि छन्दसा निबद्धानि अष्टौ पद्यानि प्रस्तौमि। अयं संस्कृत सप्ताहः, अतः संस्कृत सम्बद्धानि एव पद्यानि संभाषा इदानीं भारतदेशे अस्माकं इदं भारतं संस्कृतयुतं कथेयं प्रस्तुयते। भासते भूतले मामकी पंडितं शोभितं मामकीनं प्रियं संस्कृतं भारतं मामकीनं प्रियं भारतं दिव्यमेतत्कृतं ब्रह्मणा सुन्दरं पर्वतैकाननैश्चातिरम्यं ध्रुवा संस्कृतं भारतं प्रियं संस्कृतं भारतं जीवने हर्निशं मंगलं वै शुभं लौकिकं सर्वमेतत् सुखं जीवने हर्निशं मंगलं वै शुभं लौकिकं तत्सुखं प्राप्तु कामायतन्ते जना यत्र तन्मामकीनं प्रियं संस्कृतं भारतं कीनं प्रियं संस्कृतं भारतम् अद्रिराजो विशालतीर्थं शुभं यत्र सिन्धुर्महासागरो रत्न भुक्तं
मुक्तिदं यद्धितं मुक्तिदं यद्धितं मामकीनं प्रियं संस्कृतं भारतं मामकीनं प्रियं संस्कृतं भारतम् यत्र कृष्णेन गीतोपदेशकृता यत्र बुद्धेन मार्गोदर्शिता ज्ञानेन प्रदत्तं महत् मामकीनं प्रियं संस्कृतं भारतं मामकीनं प्रियं संस्कृतं भारतम् व्यासश्रेष्ठं महाभारतं चाद्भुतं रम्य रामायणं यत्र वाल्मीकिना यशाकुन्तकं विस्तृतं मामकीनं प्रियं संस्कृतं भारतं मामकीनं प्रियं संस्कृतं भारतम् वेद वेदांग शास्त्राणि यत्र सदा सोपदेशानि तत्त्वाश्रितां पावनं कुर्वते यत्र तन् मामकीनं प्रियं संस्कृतं भारतं मामकीनं प्रियं संस्कृतं भारतम् अंतिमं पद यत्र गंगावतीर्णा शुभा निर्मला लोकमेनं पुनातुं समतं सदा यत्र गंगावतीर्णा शुभा निर्मला पुनातुं समस्तं सदा सर्वपापञ्च हर्तुं निर्णाम यत्र तन्माम प्रियं संस्कृतं भारतं मामकीनं प्रियं संस्कृतं भारतं भास्वतो रश्मिभिर्भासते मामकीनं प्रियं संस्कृतं भारतं चन्द्रतारागणैर्मण्डितं शोभितं मामकीनं प्रियं संस्कृतं भारतं मामकीनं प्रियं संस्कृतं भारतम् सर्वेभ्यः धन्यवादाः। बहुत कमाल यार। धन्यवादाः डॉक्टर मनीष सुगरान महोदयेभ्यो संस्कृत भाषायाः महत्त्वम् अभिलक्ष्य भवद्भिः द्वितीया कविता श्राविता। वयं सर्वेपि आनन्दिताः। भवद्भ्यः पौनःपुन्येन धन्यवादाः आविष्क्रियन्ते। साम्प्रतम् एका सूचना अस्ति। जूम लिंक केवलं 40 निमेषं यावत् एव कार्यं करोति, पुनः तत्र डिस्कनेक्ट भवति, पुनः तत्र वयं युक्ता भवामः। अतः एतस्य समयः 7:30 पर्यन्तम् अस्ति। मध्ये यदि डिस्कनेक्ट भवति पुनः अस्मिन्नेव लिंक मध्ये भवन्तः पुनः युक्ता भवन्ति। अग्रे 40 निमेषपर्यन्तं प्रचलिष्यति अग्रे पुनः। अतः साम्प्रतम् अहं 10 निमेषाः सन्ति। तत्र हरियाणातः डॉक्टर राहुल पोखरियाल महोदयं निवेदयामि। भवान् तत्र हरियाणा संस्कृत विद्यापीठे बघोलायां व्याकरण विषये तत्र व्याकरण विषयस्य प्रवक्ता रूपेण कार्यरतः अस्ति। भवान् काव्यपाठाय सादरम् आह्वायते। भवतः स्वागतम्, अभिनन्दनम्। धन्यवादाः। ध्वनिः श्रूयते सम्यक्तया आयाति? जी आयाति। धन्यवादः। अस्मिन् कविसमवाये युवकविसमवाये समुपस्थितान् सर्वान् गुरुकल्पान् शिक्षाशास्त्रज्ञान् सर्वान् अपि विदुषः अहं सादरं नौनवीमि। तथा च ये अत्र कविवर्याः सन्ति सर्वेपि कविवर्यान् अपि सादरं स्वागतं करोमि। साक्षात् काव्यपाठं प्रति गच्छामि, अतः काव्यपाठं करोमि। यतोहि सम्प्रति संस्कृतसप्ताहः
प्रचलति सर्वत्र। अतः संस्कृतम् इदानीं कथं जायमानमस्ति, कथं सर्वत्र प्रसरति, कथं च दृष्ट्वा वयं कथम् अनुभवामः, तत्सर्वं मया स्वकीयेषु पद्येषु विलिखितम्। अतः भवन्तः अपि आस्वादयन्तु। सुराणां भासेयं विलसति तरां विश्वपटले, समे बाला स्पर्धते जगतीरे संस्कृतगिरा। इदं दर्शं सकलभुवनं नन्दति तरां, विभान्त्वध्येतारा खलु सुरगिरो भास्कर समा। विभान्त्वध्येतारा खलु सुरगिरो भास्कर समा। द्वितीयं पद्यं। चिरं स्थेयात्वाञ्छा चिरं स्थेयात्वाञ्छा स्ते मुनिगणवाणी त्रिभुवने, सदाचारेणो निर्मलबुधजता त्वं प्रभवता। अधीतां शास्त्राणां गहनमतिसारं सुखकरं, पुनर्देशो मे स्वर्णचटकपदं प्राप्स्यति सखे। पुनर्देशो मे स्वर्णचटकपदं प्राप्स्यति सखे। तृतीयं काव्यं। यथा कवीनां काव्यं श्रुत्वा कथम् अनुभवामः तद् विषये किञ्चित् लिखितं। जगन्मञ्चे रङ्गे जनयति न सौख्यं प्रतिजनम्, अहोरात्रं चित्तं भ्रमयति नो लोकच्छलमले। कवीनां काव्यस्ते विगलितमनसुद्धयति भो, अपारे संसारे समधिगत काव्यो हि कुशला। अपारे संसारे समधिगत काव्यो हि कुशला। इतः परम् अहं पद्यद्वयं सन्मित्राय अनम्यूट करिए राहुल जी, अनम्यूट करिए, ये आपका म्यूट हो गया। अच्छा, अब आ रही है गुरुजी?
पद्य द्वयम बोला था, उसके आगे वो बटन दब गया। अब महोदय ठीक है, इदानीं तीसरा पद्य सुना। निमेषत्रयानन्तरं पुनः एतत् पिहितं भविष्यति, इदं लिङ्क् हाँ, डिस्कनेक्ट सत्यं, सत्यं। भविष्यति, पुनः सर्वेपि वयम् अत्र युक्ताः भवामः। समय अस्ति एवं खलु। जी तृतीयं पद्यं श्रावयामि। हाँ, राहुल महोदय तावत् आरभ्यताम्। कवीनां काव्यं श्रुत्वा कथम् अनुभवामः तद्विषये किञ्चित् विलिखितमस्ति, तदपि भवन्तः आस्वादयन्तु। गुरुचरणाः आस्वादयन्तः स्वागतं, सन्ति स्वागतं। इति मम सौभाग्यं। धन्यवादाः गुरु। जगन्मञ्चे रङ्गे जनयति न सौख्यं प्रतिजनम् अहो रात्रं चेत्तं भ्रमयति नो लोकच्छलमले कवीनां काव्यैस्ते विगलितमनस्सुद्धयति भो अपारे संसारे समधिगत काव्यो हि कुशला अपारे संसारे समधिगत काव्यो हि कुशला इति अन्तिमं पद्यमासीत्। इतः परं पद्यद्वयं सन्मित्राय समर्पयामि, ततः परं स्वकीयं काव्यं समापयामि। पद्यद्वयं श्रावयित्वा। खगाये खमार्गे समित्रं व्रजन्तः खगाये खमार्गे खमेत्रं व्रजन्तः सहर्षं हि केचित् लभन्ते स्वलक्ष्यम् न सोक्ष्यन्ति तान् वेक्ष केचिद्विमूढा परं मोदते चारु सन्मित्रचेतं परं मोदते चारु सन्मित्रचेतं स्वपीडां सदा मुक्त कंठेन वक्तुं सखाय प्रिया निर्मला स्वान्तभूता विचेयास्त्वया दोषणे लोकजाले विचेयास्त्वया दूषणे लोकजाले पुनर्दुःखनासीव सन्मित्रवाक्यं पुनर्दुःखनासीव सन्मित्रवाक्यं। धन्यवादाः। शोभनं शोभनं स्वगिरा विरमामि। अत्यन्तं मधुरं काव्यं धन्यवाद। अस्माकं सुहृदवर्ये डॉक्टर राहुल पोखरियाल महोदयैः श्रावितं। भवद्भ्यः हार्दान् धन्यवादान् विज्ञापयामि। साम्प्रतम् अस्माकं लिंक कार्यं कुर्वन् अस्ति इति अस्माकं सौभाग्यं। पश्यामः कदा पर्यन्तं कार्यं करोति। साम्प्रतम् अहं गुर्जर प्रान्तात् आहूये
आचार्यं पंडित ब्रजेश गौतम महाभागं भवान् स्वकविता पाठेन अस्मान् सर्वान् अपि अभिरञ्जयतु इति। आचार्यः नमो नमः। पंडितो ब्रजेशः, स्वागतम्, अभिनन्दनम्। ध्वनिः श्रूयते वा? आम् आम् आम्, श्रूयते। एवमेव, साधु। सर्वान् अपि अत्र समुपस्थितान् विद्वद्वरेण्यान् शास्त्र संरक्षकान् प्रणिपत्य अभिसद्यस्कमञ्चं च विराजमानान् उपस्थितान् सर्वान् प्रणिपत्य सुहृदवर्यान् सस्नेहं प्रणम्य मम वाचं प्रस्तौमि। तत्र अस्मदीया एका परंपरा मंगलस्य अस्ति इति कृत्वा आदौ सरस्वत्यै सुरभारत्यै एकं सरस्वती वन्दनायै पद्यं प्रस्तूयते, सर्वे आस्वादयन्तु। अयि सुरभारति हंस विहारिणि दुःख विनाशिनि सर्वकृते, स्फटिक विधारिणि पद्म विलासिनि वेद विधायिनि मातृशुभे, असुर विनाशिनि विष्णु विलासिनि भारतवासिनि शुक्लयुते, तिमिर विनाशिनि बुद्धि विकासिनि विघ्न विनाशिनि शंकुरु मे, तिमिर विनाशिनि बुद्धि विकासिनि विघ्न विनाशिनि शंकुरु मे। इदानीं सरस्वतीं प्रणिपत्य अग्रे इदानीं साम्प्रतम् अस्मिन् युगे संस्कृतस्य कीदृशी परिस्थितिः अस्ति इति एकं पद्यं, पुनः तस्मिन् काले अस्मदीयं संस्कृतसंरक्षकाणां कीदृशं चिन्तनम् अपेक्षितम् इति प्रस्तोतुम् एकं पञ्चचामर छन्दसि प्रस्तुतं पद्यं। न संस्कृतं प्रयुज्यते न संस्कृतं समुद्यते, न संस्कृतं प्रयुज्यते न संस्कृतं समुद्यते, न संस्कृतं हि पाठ्यते न संस्कृतं प्रसार्यते। तदा अस्मदीयं चिन्तनं कीदृशं स्यादिति, तदास्मदीयचिन्तनं तथा भवेद्दि संस्कृतं, तदास्मदीयचिन्तनं तथा भवेद्दि संस्कृतं, कथं समेधतां भुवि पदे पदे क्षणे क्षणे। तर्हि वयं यां संस्कृतभाषां प्रसारयितुं समेधयितुं चिन्तयामः, प्रयत्नं कुर्मः, यसामः, तर्हि तस्याः भाषायाः कीदृशं स्वरूपं स किं किं करोति इति एकेन शार्दूलेन प्रस्तूयते। सर्वान् मेलयति ह योजयति या, सर्वान् मेलयति ह योजयति या, मात्रायते शङ्करी, लक्ष्यं तच्चरमं विबोधयति या, सञ्जीवनं सर्वदा, दुर्बुद्धिं विमलीकरोति नितरा, मस्मद्रुदं राजते, श्वासोच्छ्वासकृति प्रभूतसुरगी, राराज्यतां भारते। ईदृशी इयं संस्कृतभाषा या तद् अन्तिमम् अस्मदीय जीवनस्य अन्तिमं लक्ष्यमपि बोधयति, पुनः सञ्जीवनमपि बोधयति। तादृशी अस्मद्दं राजते, सा सम्पूर्णे भारते राराज्यतां। पुनः इयं भाषा यदा सम्पूर्णे भारते राजिष्यते तदा कीदृशः प्रभावः अस्याः भाषायाः इति प्रस्तूयते। संस्कृतं समेधतां संस्कृतं प्रवर्धतां, संस्कृतं समेधतां संस्कृतं प्रवर्धतां, संस्कृते प्रवर्धिते सुभावनां समीक्षतां, संस्कृतं समेधताम्। प्रेमलोक एदते साकमेव चल्यते, प्रेमलोक एदते साकमेव चल्यते,
उच्च नीच भेद भाव एव नो विकल्प्यते संस्कृतं समेधताम् मानसं सुधावते शान्तिभूर्विजायते मानसं सुधावते शान्तिभूर्विजायते शान्तियुक्त राष्ट्रमेव भूतले हि प्यायते संस्कृतं समेधताम् मित्रता प्रवर्धते योग्यमार्ग इक्ष्यते मित्रता प्रवर्धते योग्यमार्ग इक्ष्यते जीवने हि दुष्प्रभाव एव नो प्रजायते जीवने हि दुष्प्रभाव एव नो प्रजायते संस्कृतं समेधताम् ब्रह्म ज्ञान मेधते भारतो विजायते ब्रह्म ज्ञान मेधते भारतो विजायते भारते सुभारतं भूगुरुर्विजायते भारते सुभारतं भूगुरुर्विजायते संस्कृतं समेधताम् संस्कृतं प्रवर्धताम् इति अत्र संस्कृते प्रसरिते इदं भारतं कथं भूगुरुः भविष्यति इति अत्र प्रदर्शितं किन्तु अत्र मम मनसि खेदमपि अस्ति यद् इदानीं संस्कृतज्ञानाम् अधीतसंस्कृतानाम् आचरणं किञ्चित् दुष्करं जायमानमस्ति तदर्थमपि मनसि वा हृदि पाषाणं संस्थाप्य एकं पद्यं लिखितमस्ति तदपि भवतां पुरतः प्रस्थापयामि कृपया यदि किञ्चित् सर्वेषां तत्र सम्मतिः न स्यात् चेत् क्षमन्तां माम् तत्र शिखरिणी छन्दसि एकं पद्यं विलोक्याधीतानां व्यवहृति महो दुर्गतिगता विलोक्याधीतानां व्यवहृति महो दुर्गतिगता मदीयानान्ते चरणमपकर्षेति यसिता खला पूज्यन्ते नो अधिगतसु तत्त्वा अहह विदग्धा दग्धा सा स्वरमरसुता वेदलसिता अतः एतदपि आचरणं क्वचित् दृश्यते अतः येन अस्माकं स्वरमरसुता वेदलसिता सुरभारती संस्कृतभाषा आदग्धा अस्ति अन्ते पुनः अन्तिमं मङ्गलं कृत्वा मदीयं वाचं समापयामि दैवी गिराया समुपास्यते गी दैवी गिराया समुपास्यते गी पादैश्चतुर्भिर्ह्यभिवर्धयेन्मां पादैश्चतुर्भिर्ह्यभिवर्धयेन्मां सदा मलीकृत्य गिरं मदीयान् सदा मलीकृत्य गिरं मदीयान् नयेन्मुदा निर्वचनीयतत्त्वं नयेन्मुदा निर्वचनीयतत्त्वम् इति उक्त्वा मम वाचः विरमामि सर्वान् प्रणिपत्य सर्वान् गुरून् अग्रजकल्पान् सर्वान् प्रणिपत्य अत्र काव्यप्रस्तुतये अवसरः प्रदत्तः येन सर्वान् अपि धन्यवादान् वितनोमि नमामः। धन्यवादः युव कवये भवते सुहृदवर्याय आचार्याय पंडित ब्रजेश वर्याय भवद्भिः स्वकीयं काव्यं श्रावयित्वा अस्माकं कार्यक्रमः सफलः कृतः वयं सर्वेपि आनन्दिताः भवद्भ्यः हार्दान् धन्यवादान् समर्पये। साम्प्रतं श्री जवाहरलाल नेहरू विश्वविद्यालयात् देहलीत संस्कृत प्राच्य विद्या केन्द्रात् आह्वये श्रीमन्तं हर्षित मिश्र श्री हर्ष महोदयं भवान् सम्प्रति काव्य पाठाय सादरं निवेद्यते। श्रीमान हर्षित मिश्र महोदय धन्यवादाः। स्वागतम्। आम् आम् रवः श्रूयते?
जी श्रूयते। ध्वनि आम् जी, गाङ्गैस्तोयै अस्तु धन्यवादाः। गाङ्गैस्तोयैः मुदितमनसा स्नान्ति लोका विशोका स्नात्वा सर्वं विगतकलुषाः प्राणिनस्तं भजन्ति सर्वत्रैवं भणितिरधिकं वै महादेव शब्दैः काशीशं तं भजत मनुजाः साम्बिकं विश्वनाथं काशीशं तं भजत मनुजाः साम्बिकं विश्वनाथम्। कार्यक्रमस्य अस्य साध्यक्षेभ्यः सर्वेभ्यः उपस्थितेभ्यः संयोजकेभ्यश्च नतयः समर्पन्ते। चाथ संस्कृत भारती उत्तरांचल पक्षतः समनुष्ठीयमानायाम् अस्यां युवकवि संसदि सारस्वत समुपासकानां तत्र भवतां सनतिः स्वागतं व्याहरति अयं जनः। अतः परम् अस्यां युवकवि संसदि मम प्रियांसः ज्येष्ठाः सन्ति। तेषु नवदेहलीतः दयारामो गौतमः, तस्य चरणनलिनयोः प्रणामाञ्जलिः वितनोमि। अथ च हरियाणातः अस्ति, मूलतः उत्तराखण्ड प्रदेशीयः, मय्यः सदा स्निह्यति एवं भूतः डॉक्टर राहुल पोखरियाल महोदयः, तेभ्योऽपि प्रणामाञ्जलिः। अतः परं गुजराततः अस्ति पंडितो ब्रजेशः, तमपि नौमि। अथ च इदानीं अलंकारिक प्रवरणानाम् अंतरे यथा वयं पश्यामः, गंगा मात्रा सह संस्कृत मातुः उपमानं सदा प्रदीयते। तमभिलक्ष्य तं भावम् उररीकृत्य इदानीम् एका शास्त्रिकाले मया लिखिता गंगा प्रार्थना शिखरणी छन्दसि वर्तते, तां श्रावयामि। अपारे संसारे सकलमलनाशेन सुभगा जनो नित्यं स्नाति प्रमुदितमनोभिर्जपति ताम्। इयं पूता गंगा हरति मनमालिन्यजडताम्। इयं पूता गंगा हरति जनजाड्यं प्रतिपलम्। तथा भूता माता प्रभवति धरायां शिवकचात्। तथा भूता माता प्रभवति धरायां शिवकचात्। तस्याः गंगायाः उत्पत्तिः कुतः इति अभिलक्ष्य पद्यं कृतं। मनोजारे शम्भो शिलसिता विष्णुपदगा नराणां पापानां विषमनमुखा पुण्यसलिला। गतिः का गंगाया प्रतिपलमियं दुर्भगमयी। सदा रक्षा गंगा विमलिततरंगा भुवि जनैः। सदा रक्षा गंगा विमलिततरंगा भुवि जनैः। इदानीं तस्याः गंगायाः का स्थितिः वर्तते? यद्यपि सर्वकारैः अनेकाः योजनाः प्रचाल्यन्ते, यथा नमामि गंगे मिशन इत्यादयः, तदपि अयाः का स्थितिः वर्तते? तपः शान्तिं तोयै वितरति निजैः लोकजननी। चराणां सेवायै वहति सततं निर्मलगुडम्। सुतानां कल्याणं प्रतिनगरतो याति नगरम्। तथाप्येषावस्था विविध विधयाप्ता हि लघुताम्। तथाप्येषावस्था विविध विधयाप्ता हि लघुताम्। गंगायाः कीदृशं महत्त्वं वर्तते अस्माकं जीवने? यथा माता पुत्रं
त्यजति नहि सक्रोध विकुला यथा माता पुत्रं त्यजति नहि सक्रोध विकुला कुपुत्रं वाशीलं समुदमनसा स्निह्यति सदा कुपुत्रं वाशीलं समुदमनसा स्निह्यति सदा तथैवेयं गंगा कृतमपकृतं विस्मृतमति जनान् सर्वान् पापान् निज जलैस्तारयति च जनान् सर्वान् पापान् नपि निज जलैस्तारयति च प्रयागे काश्यां वा विविध नगरे भाति विभवा महत्त्वं वैशिष्ट्यं कथयितुमहो शक्यमथनो यतो गच्छन्ति यं कृषिकुशललोकाः प्रमुदिता समृद्ध्यै भूयात् सा खलु सहरणी देवतटिनी समृद्ध्यै भूयात् सा खलु सहरणी देवतटिनी इदानीं साधुर्क्रीडि छन्दसि गङ्गायामपशिष्टदूषितजलं व्यापारिकाणां बहु साध्यैवौषाधनेन च बहु क्षेपः स्वयं कार्यते मर्त्या मृत्युमुपागतान् बहु पशून् अत्र क्षिपन्तेत्यहो रक्षास्तात्र हि सार्वकारिषु जनैः स्वीयैः प्रयासैः सदा स्वीयैः प्रयासैः सदा गाङ्गेयं सलिलं सलिलमवहत् स्वर्गात् पृथिव्यां सदा स्वर्गीयामृतबिन्दुपूर्णममलं विश्वस्य सञ्जीवनम् पावित्र्याभरणं जलं विलसेत् यस्यास्तपिन्यापरं सा गङ्गा किल मानवागतमसः कुर्याद्विनाशं सदा कुर्याद्विनाशं सदा अन्तिमं पद्यं दिव्यै प्रवाहैश्च सुवाहयन्ती दिव्यैस्तरङ्गैश्च विरञ्जयन्ती दिव्यैश्च हृद्यैः कललैरवैश्च सा पातु गङ्गा नरपापहन्त्री सा पातु गङ्गा नरपापहन्त्री धन्यवादाः सर्वेभ्यः जयतु संस्कृतं जयतु भारतं प्रणमामि धन्यवादाः साधु आचार्याय हर्षित मिश्र महाभागाय भगवतीं भागीरथीम् अभिलक्ष्य भवद्भिः स्वकीयः पाठः संश्रावितः काव्यपाठः सुश्रावितः भवतेः हार्दान् धन्यवादान् समर्पये। इतः परं प्रयागराजतः केंद्रीय अकादमी प्रयागराजतः अहम् आह्वये श्रुति संस्कृति भगिनीं काव्यपाठाय भवती तत्र अस्मत् गुरवः अत्र उपस्थिताः सन्ति। केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री रघुनाथ कीर्ति परिसरस्य देवप्रयागस्य मान्यः निदेशकाः भवताम् आत्मजा श्रुति संस्कृति अत्र काव्यपाठं श्रावयितुं सादरम् आह्वये। नमः सर्वेभ्यः। अहं श्रुति संस्कृतिः प्रयागराजस्य केन्द्रीय अकादम्याः 12श कक्षायाः छात्रा। संस्कृत सप्ताहावसरे उत्तराखण्डस्य संस्कृत भारत्या समायोजिते अस्मिन् राष्ट्रीय युवा कवि सम्मेलने संस्कृत मातुः महिमा विषयिणीम् एकां कवितां प्रस्तौमि।
मम कवितायाः शीर्षकम् अमृता संस्कृता वाणी। यत्र वेदाः मन्त्ररूपाः क्वचित् पुनः ब्राह्मणसंज्ञकाः, यत्र चोपनिषद्विद्याः भारतीयसंस्कृतिरक्षिकाः, व्यासमुखनिसृतानि पुराणानि गायन्ति च भारतेति वृत्तम्, काव्यानि च विविधानि संगिरन्ते महनीयं भारतचरितम्। यत्र विविध शास्त्राणि प्रथयन्ति क्वचित् ज्ञानं क्वचिच्च विज्ञानं, यदर्थं च विश्वमद्य भारतस्य करोति च प्रभूत सम्मानम्। भाषया च यया दत्तः कालिदासः कविकुल गुरुः, यद्भाषया प्रदत्तोऽस्ति श्रीशंकरः सिद्धो जगद्गुरुः। प्रकृतिः वर्णिता यत्र भासहर्ष कालिदासादिभिः, संस्कृतिः चित्रिता यत्र महर्षिभिः व्यासदेवादिभिः, सुरक्षितं शब्दशास्त्रं महर्षिणा पाणिनिना यत्र, रक्षितानि दर्शनानि कपिलगौतमादिभिः तत्रैवापरतः, पोषितम् आर्यभट्टेन भारतीयं गाणितिकं शास्त्रं, तत्प्रदत्तशून्येनैव प्रभावितं विश्वस्य गणितं, संवर्धितं कणादेन आधुनिकं भौतिकविज्ञानं, चरकेण सुश्रुतेन सर्वोत्कृष्टम् आयुर्वेदज्ञानम्। पराशरेण पोषिता भारतीया यत्र कृषि विद्या, महर्षि पतंजलिना प्रसारिता विश्वे योग विद्या, संगणके युगेप्यद्य संस्कृतस्य प्रतिष्ठा महती, संगणकाय सिद्ध्यति सुरभाषा भाषा प्राकृतिकी, सर्वाः विद्याः भारतस्य संस्कृते च सर्वथा रक्षिताः, अस्मिता च भारतस्य संस्कृतेन अद्यापि रक्षिता। कथ्यते या सुरभाषा दैवी वागवा देववाणी पुनः, विश्वे सर्वासु भाषासु संस्कृतस्य सर्वोच्च सम्मानः। प्रवहति ज्ञानगंगा भाषायां च यस्यां, कस्य वा न भवेत् प्रीतिः भारत्यां च तस्यां, ऋषि मुनि समर्चिता तत् सदैवास्ति पंडित मंडिता, सुरवाण्या निगदिता महीयते भागवती गीता। यथा गंगा स्नानेनैव विनश्यति सर्वविधं पापं, संस्कृत गंगा स्नानं च हरत्यत्र त्रिविध संतापम्। भारतीया भारती सा सुरवाणी संस्कृत भारती, अहेतुकी यस्यां सदा सर्वविधा भारतीया प्रीतिः। अनया देव भाषया प्रसादिताः सर्वाश्च देवताः, अनया च निवारिताः सर्वाः पीडाः बाधाः सर्वविधाः। संतानं च यथा लोके सर्वात्मना माता संरक्षति, तथैवास्मान् भारतीयान् सर्वात्मना संस्कृतं रक्षति। अनया च सुरक्षितो वसुधैव कुटुम्बकवादः, प्रत्येकं च मानवोऽत्र मन्यतेऽपि अमृतदायादः। अमृता संस्कृता वाणी सुधाधारा मृत संजीवनी, मृतानपि जीवयति यात्र, विश्ववन्द्या लोकोपकारिणी। धन्यवादाः। धन्यवादाः भगिन्ये। श्रुति संस्कृत्ये भवती स्वरचनाभिः तत्र अस्माकं ऋषीणां मुनीनां या परंपरा वर्तते, अस्माकं पूर्वजैः ऋषिभिः इयं संस्कृतवाक् समनुष्ठिता पोषिता जीविता च इति भवत्याः कवितायाः तत्र भावाः आसन्। भवत्यै नैकाः शुभकामनाः, भवत्यै धन्यवादाः। साम्प्रतं गुरुकुल कांगड़ी संस्कृत विश्वविद्यालयात् हरिद्वारात् श्री सतीश पनेरु महोदयं सादरम् आकारयामि काव्यपाठाय। श्रीमान सतीश पनेरु महोदय। सतीश महोदय अस्ति? अस्तु। श्री लाल बहादुर अस्ति महोदय?
सतीश नास्ति महोदय मन्ये। अस्ति? जी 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 नास्ति। अस्तु अग्रे चलामः। तत्र श्री केंद्रीय संस्कृत विश्वविद्यालय देहलीत लाल बहादुर शास्त्री विद्यापीठात् दयाराम गौतम महोदयः काव्यपाठाय सादरम् आहूयते। सर्वेभ्यः नमः। स्वागतम्। संस्कृतसप्ताहं निरधिकृत्य समायोजिते अस्मिन् कविसम्मेलने श्रद्धावसरोऽयं दयारामः सर्वान् विदुषः चरणकमलेषु प्रणतन्नतिपतिः विचितांसानि। आदौ संस्कृतसप्ताहम् उदरीकृत्य समायोजितमिदं कविसम्मेलनम् इति मत्वा संस्कृताय पद्ये द्वे मया प्रहीयेते तावत्। सर्वे मनुष्याः पशवश्च लोके वैश्याश्च शूद्राः द्विजराजराजाः सम्भाषणाय धनुजल्पनाय शालिङ्ग्यदैवीं प्रसरन्तु वाचं शालिङ्ग्यदैवीं प्रसरन्तु वाचं देवीं वाचम् आलिङ्ग्य प्रसरन्तु इति सामान्येन। जिगीषया संस्कृतमेव पश्येत् बुभुक्षया संस्कृतमेव पश्येत् प्रपीत्सया संस्कृतमेव पश्येत् सर्वेप्सया संस्कृतमेव पश्येत्। संस्कृताय ये पद्ये समर्प्य अधुना अहम् अस्माकं शरीरिणां स्तुतिमतिरिच्य किमपि कर्म प्रधानं न विद्यते इति मत्वा शङ्कराय समर्प्यन्ते कानिचन पद्यानि मया। महावीवृत्ते वदन सदन विष्टः शङ्कर शम्भुरूपो हृदयपटल मध्ये योऽस्ति सुस्थो महेशः करणबलनियन्ता पापहन्ता परेशः शमयतु परितापं मामकं कर्म जातं शमयतु परितापं मामकं कर्म जातम्। अपरं विषम विषधराणां बन्धनं कण्ठदेशे रविशशि शुभनेत्रे पार्वती वामभागे कलितकुटिलकेशान् भारदेशे वितन्वन् हृदयपुटकदेशे राजतां नित्यमेवम्। रसगुणपरिपूर्णं चोत्तमं नास्ति काव्यम् कथमिह विबुधानां सम्मुखे स्थापयामि। हिमगिरितनये त्वं काव्यदे काव्यसारे सह गणपति शम्भो काव्यमार्गं प्रदेहि सह गणपति शम्भो काव्यमार्गं प्रदेहि। दिशि विदिशि चरण्यः सज्जनान् पाति नित्यं गजवदन गुरुस्त्वं ज्ञापयं लोकविद्याम्। हिमगिरिशिखरेर्यः संस्तुतो भाति लोके शमयतु परितापं मामकं भाग्यसंस्थं शमयतु परितापं मामकं भाग्यसंस्थम्। भगवति शिवकान्ते सौम्यरूपे विशाले भुजगगल समेते पाहि नो नित्यमेवम्। अनरिजन समाजः स्यात् समो मोदतां भोः ग्रथयति कवितायां त्वां सदैवैतदर्थम् ग्रथयति कवितायां त्वां सदैवैतदर्थम्। कलुषितमतिमन्तं मां विमूढं भवेशः चरणकमलताड्यं ताडयन् सौख्यमेतात् मयमय कुतडाके
ज्ञानहीने कूपे पतितमिह शिवस्याश्रयं याचमानम् पतितमिह शिवस्याश्रयं याचमानम् सुखमपि विपरीतं दुःखमेवं ददाति निज परिजन संगः पीडयन् सौख्यमेति चितधन विभवोऽसौ मार्यते वै धनेन न सुखमिह समाजे सम्भुमे कङ्गतोऽहम् न सुखमिह समाजे सम्भुमे कङ्गतोऽहम् हिमशिखरि निवासी भक्तवाञ्छासुरद्रुः विषम विषनियन्ता पातकस्यात्र हन्ता विधिकृत विधिमेतं यः करोतीव लोके प्रथयतु सुखपुञ्जं भक्तभक्त्येकलभ्यः प्रथयतु सुखपुञ्जं भक्तभक्त्येकलभ्यः भवविभववनान्ते दुःखमेकं प्रकृष्टं विधिकृतिविधिदत्तं प्राप्य रौतीव चित्तं चरणकमलसंस्थं पातकं पुण्यमार्गं प्रदिशतु शुभकारी तं व्रजेयं त्वदन्यं प्रदिशतु शुभकारी तं व्रजेयं त्वदन्यं वयसि ममनुयूनि प्रेमिका चिन्तयात्मा सरति कृतिमार्गं यः करोतीव सभ्यान् परिणतमतिरेशोऽहं दया रामनामा गजमुखमविलक्ष्य प्राप्तुकामः शिवस्य गजमुखमविलक्ष्य प्राप्तुकामः शिवस्य अन्तिमम् अगणित सुख शास्त्रैर्गीयमानं समन्तात् अगणित करुणायाः मण्डलं राजराजम् प्रतिदिनमिह वन्द्यैर्वन्द्यमानं भवेशम् वचन रचन दक्षोऽहं कथं भावयेयम् वचन रचन दक्षोऽहं कथं भावयेयम् सर्वाङ्गुशः प्रणम्य धन्यवादः सुहृदवर्याय दयाराम गौतम महोदयाय। भवतां काव्यपाठं श्रुत्वा वयम् आनन्दिताः, भवते साधुवादाः। साम्प्रतम् उत्तराखण्ड संस्कृत विश्वविद्यालयतः हरिद्वारतः अहम् आमन्त्रये आचार्यं सुनील गहतोड़ी महोदयं। कृपया भवान् स्वकीयं काव्यपाठं श्रावयित्वा अस्मान् आनन्दयतु। श्रीमान सुनील गहतोड़ी महोदय। धन्यवादः विशाल महाभागानां। नमः सर्वेभ्यः। अहं सुनीलः अधुना संस्कृत साप्ताहिक महोत्सवे संस्कृत महत्ता विषये संस्कृत कवितां श्रावयामि। आशास्महे भवन्तः ध्यानेन श्रोष्यन्ति। अनुष्टुप् भुजंग प्रियात छन्दसि च वर्तते इदं संस्कृत कविता। इमा संस्कृत कविता शिष्टाचारेण संयुक्ता भाषा सूयातु भाषिणी पर्वसाप्ताहिक यस्याः तां सुभाषां नमाम्यहम्। संस्कृतवाक संयुक्ता नम्रवर्णादिभाषकम् सभ्याचार संयुक्ता अमरवाचन्नमाम्यहम्। रत्नेषु हि यथा स्वर्णः पुष्पेषु कमलो वरम् जीवेषु मानवः श्रेष्ठः भाषासु संस्कृतो भवेत्। अधुना भुजंग प्रियात् छन्दसि संस्कृत भाषायाः महत्त्वः दृश्यते। सुभाषा विशाला पुरा भारतीया प्रिया कोकिलाता विनम्रा हि संज्ञा
सुवर्णा समाना गुणानां च देवी विशिष्टां सुसाभ्यां नमामो वयं तां विशिष्टां सुसाभ्यां नमामो वयं तां भवत्या हि साब्दा अमर्त्या समाना यथा ते रसानां हि चर्चा विशाला तथा ते प्रकाशो हि उच्चैः धराया विभिन्नाकृतीनां विभिन्नः सुभासा विभिन्नाकृतीनां विभिन्नः सुभासा कवीनां हि वाचा भवन्ति प्रकाशः सुधानां हि भासा ऋषीणां हि भासा सुबोधा सुरम्या सदा वन्दनीया सुबोधा सुरम्या सदा वन्दनीया सदा वन्दनीया सदा पूजनीया सदा वन्दनीया सदा पूजनीया। धन्यवादाः सर्वेषां महाभागानां विशाल महोदयानां। धन्यवादः सतीश पनेरु महोदयाय। साम्प्रतम् अहम् आकारयामि सुश्री प्रमा भगिनीं कवितां श्रावयितुं। भवती अस्माकं गुरूणाम् आत्मजा वर्तते, डॉक्टर अरविंद नारायण मिश्र महोदयानां। भवत्याः स्वागतम् अभिनन्दनम्। नमो नमः। संस्कृत सप्ताह अवसरे संस्कृत भारती उत्तरांचल द्वारा आयोजिते अस्मिन् युव संस्कृत सम्मेलने अहं प्रमा मिश्रा एकां संस्कृत कविताम् आदाय प्रथम वारम् उपस्थिता अस्मि। मम कवितायाः शीर्षकम् अस्ति गंगे तव महिमा गेयः। अहं LLM कक्षायाः छात्रा अस्मि। अधुना गंगाद्वारात् हरिद्वारात् मातुः गंगायाः कविता गानं श्रूयन्ताम्। तव महिमा गेयः गंगे तव महिमा गेयः गंगे तव महिमा गेयः। हे सुरसरी त्वमेव मंदाकिनी त्वं गंगा त्वं ज्ञानदायिनी त्वं विमला त्वं पाप विनाशिनी त्वं सुजला त्वं पुण्यदायिनी त्वमसि सदा ध्येया। गंगे तव महिमा गेयः। कलमशहारिणी दुख निवारिणी रोगनाशिनी दोष हरिणी कल कल झरझर स्वर्णादिनी वृष्टिदायिनी त्वमसि सदा सेव्या। त्वं गंगे तव महिमा गेयः। त्वं सतपथगा त्वमसि त्रिपथगा त्वं धनदासी त्वमेव प्राणदा त्वं जनदासी मोक्षदा त्वं हितकारिणी कष्ट निवारिणी त्वमसि सदा सेव्या। गंगे तव महिमा गेयः। धन्यवादः। धन्यवादः प्रमा भगिनी। भवती प्रथमवारम् अस्मिन् कवि समवाये स्वकीयां कवितां श्रावितवती। भवत्यै नैकाः शुभकामनाः। साम्प्रतं सुनील गहतोड़ी महोदयः उपस्थितः अस्ति। सुनील गहतोड़ी महोदयः पठिता तेन। अस्तु। अभिषेक परगाई महोदय अस्ति। अच्छा, अभिषेक परगाई सुनील गहतोड़ी महोदय ने कविता तो पठिता। जी जी जी। अस्तु, सम्यक् अस्ति। तर्हि सतीश पनेरु दृश्यते।
तत्र कदाचित् नेटवर्क समस्या भवेत्, अतः साम्प्रतम् एकां लघ्वीं गलज्जलिकां ह्यस्तन रात्रौ अहमपि लेखितुं प्रयतितवान्, तां श्रावयामि। साम्प्रतं समग्रेऽपि विश्वे संस्कृत सप्ताह महता वैभवेन आचर्यते, अतः अस्मिन् संस्कृत समवाये संस्कृत सप्ताहे के कार्यक्रमाः भवन्ति तदभिलक्ष्य मया इयं संस्कृत गलज्जलिका अत्र प्रस्तूयते। वन्दे संस्कृत भारती। संस्कृत भारती निखिलेऽपि विश्वे वर्तते व्याप्ता। संस्कृत भारती निखिलेऽपि विश्वे वर्तते व्याप्ता। सकल जनता स्वकीयं जीवनं संस्कृतमयं कुर्यात्। सकल जनता स्वकीयं जीवनं संस्कृतमयं कुर्यात्। शिशूनां मातृभाषा दियम् अमृतमयी वाणी। शिशूनां मातृभाषा दियम् अमृतमयी वाणी। जनानां दैनिकी व्यवहार भाषा देववाणीयम्। जनानां दैनिकी व्यवहार भाषा देववाणीयम्। गृहं संस्कृतमयम् गृहं संस्कृतमयं स्यात् राष्ट्रमस्माकम्। गृहं संस्कृतमयं स्यात् राष्ट्रमस्माकम्। तदर्थं भारते आयोज्यते सप्ताहयज्ञोऽयम्। तदर्थं भारते आयोज्यते सप्ताहयज्ञोऽयम्। श्रावणी पूर्णिमायां मन्यते संस्कृतदिनं पुण्यम्। श्रावणी पूर्णिमायां मन्यते संस्कृतदिनं पुण्यम्। संस्कृत भारती निखिलेऽपि विश्वे वर्तते व्याप्ता। सकल जनता स्वकीयं लोकव्यवहारं कथं कुर्यात्। सकल जनता स्वकीयं लोकव्यवहारं कथं कुर्यात्। क्वचित् गायन्ति गीतानि क्वचित् रमणीय काव्यानि। साम्प्रतं विविधाः कार्यक्रमाः सर्वत्र समायोज्यमानाः सन्ति। तर्हि ते के कार्यक्रमाः सन्ति? क्वचित् गायन्ति गीतानि क्वचित् रमणीय काव्यानि। मधुरस्तोत्राणि रम्यानि सुभाषित नीतिवचनानि। मधुरस्तोत्राणि रम्यानि सुभाषित नीतिवचनानि। शिक्षकाः शिक्षिका श्रेष्ठा च पितरो मातरो ज्येष्ठा। शिक्षकाः शिक्षिका श्रेष्ठा च पितरो मातरो ज्येष्ठा। युवानः बालका वृद्धा तरुण्यो बालिकाः सर्वे। युवानः बालकाः वृद्धा
तरुण्यो बालिकाः सर्वे प्रमुदिताः गुञ्जनं श्रुत्वा हृदये संस्कृतं धृत्वा प्रमुदिता संस्कृतं श्रुत्वा हृदये संस्कृतं धृत्वा संस्कृत भारती निखिलेऽपि विश्वे वर्तते सिद्धा संस्कृत भारती निखिलेऽपि विश्वे वर्तते व्याप्ता। पुनः श्रावणी पूर्णिमायां किं किं भवति का अस्माकं परंपरा तदभिलक्ष्य अन्तिमं पद्यं केशवपनं गणस्नानं केशवपनं गणस्नानं जलतीर्थेषु गंगायां केशवपनं जलस्नानं जलतीर्थेषु गंगायां ऋषीणां पूजनं यज्ञोपवीतं धार्यते पूतम् ऋषीणां पूजनं यज्ञोपवीतं धार्यते पूतम् गुरु निज शिष्य हस्ते दक्षिणे बध्नाति रक्षां च गुरु निज शिष्य हस्ते दक्षिणे बध्नाति रक्षां च पुनः शिष्योऽपि कुरुते पादयो साष्टांग प्रणिपातम् पुनः शिष्योऽपि कुरुते पादयो साष्टांग प्रणिपातम् संस्कृत भारती निखिलेऽपि विश्वे वर्तते व्याप्ता सकल जनता स्वकीयं जीवनं संस्कृतमयं कुर्यात् शिशूनां मातृभाषा स्यादियं संस्कृतमयी वाणी शिशूनां मातृभाषा स्यादियं अमृतमयी वाणी जनानां तेनिकी व्यवहार भाषा वेदवाणीयम् संस्कृत भारती निखिलेऽपि जगति वर्तते व्याप्ता। धन्यवादाः। साम्प्रतम् अहम् अस्य कार्यक्रमस्य सभाध्यक्षान् आदरणीयान् गुरुवर्यान् कविपुंगवान् डॉक्टर प्रकाश चंद्र पंत महाशयान् आकारयामि सादरं काव्यपाठं श्रोतुम् अपि च ये अस्माकम् अखिले भारतात् अत्र यूनः कवयः समागत्य स्वकीयानि काव्यानि श्रावितवन्तः तेभ्यः भवतां पक्षतः आशीर्वादाः आशीर्वचनानि स्युः तेषां प्रेरणं मार्गदर्शनं भवतु। डॉक्टर प्रकाश चंद्र महाभागाः अस्मत् गुरवः सादरं विनिवेद्यन्ते। ये सतीश पनेरु अत्र मन्ये तस्य सः न कृतवान् अत्र दृश्यते चेत् सतीश पनेरु एकः अवशिष्टः अस्ति। अपरः हाँ और डॉक्टर मिश्र जी मिश्र महाभागा दृश्यन्ते अस्तु अहं तु अयम् अवधानेन शृणोति राजन्। नहीं तर्हि भवदीयं काव्यपाठं वयं श्रोतुकामाः। अद्य तु भवतामेव काव्यपाठः भवेदिति। तो अस्तु अद्य गणेश चतुर्थी राहुल पोखरियाल महोदय अभी राहुल जी को बधाई एक बार पुनः ये विद्या वारिधि इत्युपाधिं संप्राप्य उत्तमां संस्कृत कवितां श्रावितवन्तः नत्वा सरस्वतीं देवीं
गणाधिपं ततः परम कवीन सर्वान् तथा नत्वा काव्यपाठं करोम्यहम्। गणेश चतुर्थी अत्र कूर्मांचलेषु महत्या श्रद्धया समायोज्यते, अतः आदौ पद्यत्रयं गणाधिपं प्रति स्वभावांजलि रूपेण यस्य पाणौ सदा शोभते मोदकं मूषको वर्तते शोभनं वाहनं। यस्य पाणौ सदा शोभते मोदकं मूषको वर्तते शोभनं वाहनं। सिद्धिदं सौख्यदं तंच विद्यानिधिं श्री गणेशं नमामो वयं श्रद्धया। आदिपूज्यश्च यो देववन्द्यस्तथा विघ्नवल्लीकुठारश्च यो वर्तते शूर्पकर्णं समे तंचलंबोदरं श्री गणेशं नमामो वयं नित्यशः। अंबिका दक्षिणे यस्य संशोभते पार्वती यस्य माता पिता शंकरः भ्रातरं कार्तिकेयस्य तं शक्तिदं श्री गणेशं नमामो वयं सादरं। श्री गणेश नमामो वयं श्रद्धया। एवं प्रकारेण भगवन्तं गणाधिपं नत्वा तत्र एका गलज्जलिका संस्कृत सप्ताहोपलक्ष्ये अयं कार्यक्रमः। अत्र अस्माकं ज्येष्ठाः पूज्याः कवयः अन्येपि सन्ति। तत्र के इति शीर्षकेण ततः एव पंक्तिचतुष्टयं पठामि। यथा विशाल भट्ट महोदयेन अत्र कर्णप्रिया सुमधुरा नवा नव्या भव्या गलज्जलिका अत्र पठिता, तद्वदेव बहूनां वर्षाणां पूर्वमेव इयं रचना कृता आसीत्। सुराणां वागियं स्यालोक भाषा संवदन्ते के। सुराणां वाक् लोक भाषा स्यात्। सुराणां वागियं स्यालोक भाषा संवदन्ते के। ये कवयः, ये युवानः कवयः अत्र उपस्थिताः, ये अन्ये च सर्वत्र संस्कृत भाषां प्रचारयन्तः सन्ति, प्रसारयन्तः सन्ति, लिखन्तः, पठन्तः, स्मरन्तः, शृण्वन्तः, पश्यन्तः, जनान् दर्शयन्तश्च, तान् विहाय अन्यान् तान् जनान् अभिलक्ष्य इयं गीतिः पठ्यते। परं ये संस्कृतं सततं वदन्ति सज्जनास्ते के। सुराणां वागियं स्यालोक भाषा संवदन्ते के। गवां संरक्षणं स्यात् पालनं स्यात् भारते देशे। परम गोपालका ये सन्ति लोके सज्जनास्ते के। परम ये संस्कृतं सततं वदन्ति ते जनाः के। भृशं सर्वं पयः खलु दूषितं सरितां जनैर्नित्यं। नदीनां रक्षणार्थं ये यतन्ते सज्जनास्ते के। सुराणां वागियं
स्यालोक भाषा संवदन्ते के पलाण्डुं तण्डुलं द्विदलं तथा शाकानि क्रेतुं ये पलाण्डुं तण्डुलं द्विदलं तथा तैलं च क्रेतुं ये समर्था तादृशा अंबानी तुल्या श्रेष्ठिनः के सुराणां वाग्यं स्यालोक भाषा संवदन्ते के परम ये संस्कृतं सततं वदन्ति सज्जनास्ते के। धन्यवादः। अत्र डॉक्टर मनीष जुगरान महाभागा, डॉक्टर राहुल पोखरियालः, राहुलस्य नाम्नि पोखरियाल इति पदं नूनमेव वक्तव्यं, नो चेत् राहुल गांधी इत्यत्र ध्वनिः गच्छति। अतः राहुल पोखरियालः, पंडित ब्रजेश गौतमः, हर्षित मिश्रः श्रीहर्षः, श्रुति संस्कृतिः, उत्तमा कविता श्राविता, दया राम गौतमः, सुनीलः गहतोड़ी इत्यादिभिः कविभिः सुकविभिः अत्र काव्यपाठः कृतः। संयोजकः आचार्य विशाल प्रसाद भट्टः, यस्य विशाल कीर्तिः विशाल प्रसादेन उत्तमतया अस्य समग्रस्यापि कार्यक्रमस्य संयोजनं विहितम्। अस्माकं संस्कृत भारती पक्षतः ये ज्येष्ठाः गुरवः माननीयाः सम्माननीयाः प्रोफेसर प्रेमचंद शास्त्री महोदयाः, डॉक्टर अरविंद नारायण मिश्र महोदयाः एवं च अन्ये प्रोफेसर वनमाली विश्वाल महाभागाः अत्र उपस्थिताः, तान् सर्वान् अपि अहं नत्वा स्वकीयां वाचं विरमयामि। प्रमा मिश्रा अत्र LLM छात्रा अस्ति, तथापि तया संस्कृत गीतं प्रस्तुतम्, अतः सापि नूनमेव धन्यवादार्हः। एवमेव अहं चिन्तयामि वयं सर्वे संस्कृतस्य प्रचाराय सततं यत्नं करिष्यामश्चेत् तद्दिनं दूरे नास्ति यत् यदा इयं सुरवाक् इयं सुरवाणी देववाणी जनवाणी भवेत्। इत्यों नमः। धन्यवादाः पूज्येभ्यः गुरुवर्येभ्यः। साम्प्रतम् अहं कार्यक्रमस्य संयोजकान् आदरणीयान् गुरुवर्यान् डॉक्टर अरविंद नारायण मिश्र महाभागान् निवेदयामि यत् भवन्तः अस्मिन् कवि समवाये ये अस्माकं ज्येष्ठाः वरिष्ठाः श्रेष्ठाः महान्तः विद्वांसः कवयः समागताः तेभ्यः अपि च ये तत्तत् प्रदेशेभ्यः युवानः अत्र संस्कृत कवितां श्रावयितुं समुपस्थिताः समागताः तेभ्यः सर्वेभ्यः धन्यवाद वचनानि आविष्कृत्य अस्माकं कृते स्वकीयं आशीर्वचनं प्रयच्छन्तु। विशाल अस्माकं हरि ओम। जी श्रूयते। विशाल जी, अस्माकं कार्यक्रमस्य ये संरक्षकाः सन्ति मान्याः प्रोफेसर प्रेमचंद शास्त्री वर्याः सन्ति, मार्गदर्शकाः प्रांत संगठन मंत्रिणः श्रीमन्तः योगेश विद्यार्थी वर्याः सन्ति। उभयोः अपि चेत् संबोधनं स्यात् उद्बोधनं स्यात् मन्ये तावत् तर्हि अस्माकं कृते उत्साहवर्धनाय भविष्यति। अतः मदीया एतादृशी भावना वर्तते यत् आदौ योगेश विद्यार्थी वर्यान् पश्चात् तत्र प्रेमचंद शास्त्री वर्यान् तत्र आहूय एकवारं आशिषा अस्मान् तत्र संबोधनं कारयन्तु इति मदीया भावना। विशाल जी। अस्तु निश्चयेन। अत्र अस्माकं संस्कृत भारत्याः प्रांत संगठन मंत्रिणः श्रीमन्तः योगेश विद्यार्थी महाभागाः उपस्थिताः सन्ति। भवन्तः सादरं विनिवेद्यन्ते अस्माकं सर्वेषामपि युवकवीनां मार्गदर्शनाय उत्साहवर्धनाय च भवन्तः संस्कृताय समर्पित जीवनं भवतां हार्दिकं स्वागतम्। विशाल जी धन्यवाद।
नमस्कारः सर्वेभ्यः। एवमस्ति महोदय, सर्वेषां कृते पूर्वं तो शुभाशयः। अहं तो एकस्मिन् गृहे अस्मि, कस्यचित् गृहे आगतवान् अस्मि। तो एवमस्ति, भवन्तः साक्षात् शास्त्री महोदयम् आह्वयतु। हरि ओम्, श्रूयते वा? क्रियते महोदय उच्यन्ताम्। शास्त्री महोदयम् आह्वयतु। शास्त्री महोदय। सर्वेभ्यो नमस्कारः, प्रणामः। महत् सौभाग्यं, प्रसन्नतायाः अपि आशायाः अपि सञ्चारः जातः। इदानीम् एतादृशाः युवानः अस्माकं कवयः विद्यन्ते। भवद्भिः एव सर्वैः संस्कृतस्य रक्षणस्य दायित्वमस्ति, भारः अस्ति। कवि सम्मेलने वयम् उत्तमः श्रोतारः भवेम, तावदेव पर्याप्तमस्ति। पुनरपि अत्र अहं पश्यामि बनमाली विश्वाल महोदयः दृश्यते। प्रारम्भे महोदयस्य सम्भवतः कविता पाठः जातः, अहं तस्य कवितां न श्रुतवान्, परन्तु बहुवर्षेभ्यः महोदयम् अहं सम्भाषण सन्देशे पठामि। तो इदानीम् एषा द्वितीया तृतीया पंक्ति आगता अस्ति। एवमेव अग्रे सरामः, संस्कृत मातुः रक्षणं कुर्मः। पुनः सर्वेभ्यः नमस्कारः, शुभाशयः, धन्यवादः, नमो नमः। धन्यवादाः पूज्येभ्यः गुरुवर्येभ्यः। भवताम् आशीर्वादः, भवतां वरदहस्तः अस्माकं सर्वेषाम् अपि कार्यकर्तॄणाम् उपरि सर्वदा भवति। भवतां मार्गदर्शनं वयं सर्वदा प्रत्यक्षरूपेण प्राप्नुमः एव। भवद्भ्यः पुनः पुण्येन धन्यवादान् आविष्कृत्य सादरं नमामि। साम्प्रतं आकारयामि कार्यक्रम संयोजकान् आदरणीयान् मिश्र गुरुवर्य। अये मदीये सुरसे विशारदे सुसंस्कृते विश्वविधात्री देवते सदा त्वदीयं विमलं पदाम्बुजं नम्र भावेन समर्चयामहे। पातु नो निक्षग्रावा मतिहेम्नः सरस्वती प्राज्ञेतर परिच्छेदं वचसैव करोति या। मान्याः, संस्कृत सप्ताहस्य शुभावसरे समायोजिते अस्मिन् युव संस्कृत कवि सम्मेलने तत्र भवतां समेषां उपस्थितिं गाम्भीर्यं च विलोक्य कविता पाठं च कृत्वा निशम्य अयं ह्लादम् अनुभवति। कार्यक्रमे अस्मिन् अस्माकं ज्येष्ठाः संस्कृत विद्वांसः, संस्कृति रक्षकाः, साहित्य मर्मज्ञाः, रघुनाथ कीर्ति परिसरस्य राष्ट्रीय संस्कृत विश्वविद्यालयस्य रघुनाथ कीर्ति परिसरस्य मान्याः निदेशकवर्याः प्रोफेसर वनमाली विश्वाल महाभागाः विलसन्ति। येषाम् उपस्थिति मात्रेण ये युवानः कवयः सन्ति, ये नूतनाः तरुणाः कवयः सन्ति, तेषाम् औत्सुक्यं, तेषाम् उत्साहस्तावत् निरन्तरं वर्धमानं प्रतिगच्छति। तथाविधान् मान्यान् प्रोफेसर वनमाली विश्वाल महोदयान् प्रति संस्कृत भारती उत्तरांचल पक्षतः अयम् अरविन्दः कार्तज्ञम् अर्पयति सादरम्। अस्माकं संरक्षकाः मान्याः
प्रोफेसर प्रेमचंद्र शास्त्री वर्याः सन्ति। येषां मार्गदर्शने येषां संरक्षणे वयं प्रतिपलं प्रतिदिनं प्रतिसप्ताहं प्रतिमासं प्रतिवर्षं वर्षं एतादृशान् कार्यक्रमान् कुर्मः। वयं संस्कृतं प्रति निरन्तरं सोत्साहेन संलग्नो भवामः। तथा विधान प्रेमचंद्र शास्त्री वर्यान् प्रति हार्दं कार्तज्ञम् आविष्करोमि। अस्य कार्यक्रमस्य मान्याः अध्यक्षवर्याः, अस्माकं अनुजकल्पाः, अस्माकं सहकर्मिणः सहैव ये कार्यं कुर्वन्ति, तथा विधान डॉक्टर प्रकाश चंद्र पंत महोदयान् प्रति अयम् अरविन्दः उत्साहवर्धनाय ये नूतनाः कवयः सन्ति तेषां सर्वेषामपि उत्साहवर्धनाय हार्दं कार्तज्ञम् अर्पयति। संचालकत्वेन अहं विशाल भट्ट महोदयं प्रशंसां करोमि। सफल संचालनाय तत्र धन्यवादम् अर्पयामि। ततः प्राग् विभिन्नेभ्यः प्रान्तेभ्यः ये नूतनाः कवयः सन्ति, आगामिनि वर्षे येषां काव्यं वयं शृणुमः, समये समये काव्यरसास्वादनं कुर्मः। तथा विधान ये कवीन् प्रति ये विभिन्नेभ्यः प्रान्तेभ्यः संयुक्ताः सन्ति, योजिताः सन्ति विशाल भट्ट महोदयेन, तान् सर्वान् अपि प्रति अयम् अरविन्दः संस्कृत भारती उत्तरांचल पक्षतः सादरं कार्तज्ञं समर्पयति। अहं दृष्टवान् आसम् कार्यक्रमेऽस्मिन् गुर्जर प्रान्ततः, हरियाणा प्रान्ततः, उत्तर प्रदेशतः, उत्तराखण्डतः तावत् तत्र स्थितेभ्यः विभिन्नेभ्यः जनपदेभ्यः प्रतिनिधित्वं सञ्जातम्। अस्य स्वरूपम् अखिल भारतीयं सञ्जातम्। अस्य तत्र महिमा अपि अखिल भारतीय एव सञ्जातः। एतदर्थं संचालकं विशाल भट्ट महोदयं, वस्तुतः अयं विशालः अस्तित्व अस्माकं विद्यार्थी, किन्तु कार्येण अयं विशालतमं कार्यं करोति। अतः तत्र विशाल महोदयं प्रति विशालं कार्तज्ञम् अर्पयति अयम् अरविन्दः संस्कृत भारती उत्तरांचल पक्षतः। सर्वेपि अस्मदीयाः एव। केचन संस्कृतज्ञाः सन्ति, केचन तत्र नूतनाः संस्कृत कवयः सन्ति, केचन संस्कृतज्ञाः संस्कृत कवयस्य सन्ति। अहं तत्र श्रोता रूपेण संयोजकत्वेन मदीया उपस्थितिरासीत्। तत्र काव्यं श्रुत्वा विभिन्नेभ्यः कविभ्यः तत्र यत् काव्यं प्रस्तुतं तत् काव्यं श्रुत्वा अहं ह्लादम् अनुभवामि, मनसि तत्र आनन्दम् अनुभवामि। अतः पुनरेकवारं ये कविभ्यः सह अन्ये ये संलग्नाः आसन्, तथा विधान श्रोतृजनान् अपि, येषां कविता अत्र नैव सञ्जाता आसीत्, कविता पाठः नैव सञ्जातः आसीत्, तथा विधान श्रोतृजनान् प्रति विशिष्टं कार्तज्ञं, विशिष्टा कृतज्ञ भावना, विशिष्टां कृतज्ञता भावनाम् अहम् अर्पयामि, समर्पयामि। और पुनः समय समय
एतादृशान् कार्यक्रमान् समायोजयितुम् अहं भवन्तं तत्र निवेदनं करिष्यामि। भवन्तः पुनः अस्मिन् मुखपटले अस्मिन् तत्र तरंग माध्यमे आगत्य समागत्य संप्राप्य कविता पाठं विधास्यन्ति इति मे विश्वासः। सर्वान् अपि अन्ते सादरं प्रणम्य अहं विरमामि। विशाल भट्ट महोदयं तत्र संकेतं प्रदाय। विशाल भट्ट। धन्यवादः गुरुवर्येभ्यो। भवताम् एव प्रेरणया अयं कार्यक्रमः सफलः सञ्जातः। ह्यस्तन रात्रौ भवतां दूरवाणी यदा आगता अयं कार्यक्रमः आयोजनीयः इति, तदा अहं प्रयत्नं कृतवान्। भगवत् प्रसादात् इदं युव संस्कृत कवि सम्मेलनम् अखिल भारतीय स्वरूपं प्राप्तवान् इति महान् आनन्दः। भवतां सर्वेषां ज्येष्ठानां गुरूणां विदुषां आशीर्वादेन प्रत्यक्ष उपस्थित्या च अयं कार्यक्रमः सफलः सञ्जातः। तथा च मम ये मित्राणि मदीयं निवेदनम् अङ्गीकृत्य एकवारमेव दूरभाषया मया सम्पर्कः साधितः। भवन्तः मदीयं निवेदनम् अङ्गीकृत्य अत्र समागताः, स्वकीयानि मधुराणि काव्यानि च श्रावितवन्तः। भवद्भ्यः सर्वेभ्यः अपि अहं हार्दान् धन्यवादान् विज्ञापयामि। पुनरागमनाय च निवेदनं करोमि। अग्रे पुनः अग्रिमे काले अग्रिमे वर्षे यदा कदापि एवं विधः कार्यक्रमः समायोज्यते तत्र भवन्तः पुनः एवमेव प्रकारेण समुपस्थिताः भविष्यन्ति। इदं मे विश्वासः। साम्प्रतम् अहम् आयुषी भगिनीं निवेदयामि। भवती शान्ति मन्त्रम् उक्त्वा अस्य कार्यक्रमस्य सम्पूर्तिं करोतु इति। यतो हि अत्र द्वयोः भगिन्योः अत्र अद्य कार्यक्रमे सहयोगः प्रतिभागिता च आसीत्। इयमपि तत्र काश्यां सम्पूर्णानन्द विश्वविद्यालये अस्याः जनकः वेद विभागे प्राध्यापकः अस्ति। तेषां पुत्री अस्ति। मया सह अद्य आदिनं तकनीकी कार्ये साहाय्यं कृतवती, भोजनमपि न कृतवती, आदिनं तत्र साहाय्यं प्रदत्तवती। अतः शान्ति मन्त्रं वक्तुम् अहं निवेदयामि। आयुषी भगिनी। नास्ति चेत् सर्वे भवन्ति सुखिनः इति मंगलपाठं कुर्मः। विशाल जी। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। आयुषी, आपके लिए भवत्याः कृते मदीया मंगल कामना अस्ति भगिनी। बिटिया रानी, तकनीकी सहयोगाय तत्र स्तुत्याः प्रयासः कृता आसीत् भवत्या अनेन अस्माकं विद्यार्थिना विशाल भट्ट महोदयेन उक्तम्। धन्यवाद। सर्वेभ्यः धन्यवाद वचांसि उक्त्वा अयं कार्यक्रमः संपन्नताम् आप्नोति। इदं संस्कृत युव कवि सम्मेलनम् अत्रैव संपूर्तिं प्रति याति। भवतां सर्वेषां हार्दिकं स्वागतं। धन्यवादः। अस्तु विशाल जी, भवन्तमपि पुनः एकवारम् अहं तत्र सन्तोषभावं प्रकाशयामि। धन्यवादः। स्तुत्याः प्रयासः आसीत्। शुभरात्रिः, शुभकामनाः सर्वेभ्यः। भवेत् तावत् शुभं मङ्गलं। पुनः मिलामः। नमो नमः।